ॐ नमो भगवते वासुदेवाय। श्री कृष्ण कवचम्। वसुदेव सुतं देवं कंसचाणूरमर्थनं देवकी परमानंदं कृष्णं वंदे जगद्गुरुं प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीं सर्वान् सर्वशास्त्र विशारदान् श्रीकृष्ण कवचं वक्ष्ये श्रीकीर्ति विजयप्रदं कांतारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बर्हिपिञ्छलसन्मौलिं शरच्छन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनोपूतनाहन्ता नासां शकटमर्तनः यमलार्जुनहृत्कर्णो कपोलौ नगमर्तनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीनदृत् ओष्ठं देनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जगनं शिशुपालः ऊरुपाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् इति श्रीकृष्णकवचं सम्पूर्णम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते।
हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। ॐ तत्सत् सर्वं श्री कृष्णार्पणमस्तु।